ॐ oh. महागणाधिपतये नमः गङ्ग्लं क्षिप्रगणपतये नमः मम वक्त्री सरस्वती तिष्ठतु कालाम्बुवाह इव ते कामाक्षि पुष्करमद कुरुते कटाक्षः पूर्वपरं क्षणरुचा समुपैति मैत्री अन्यस्तु सन्ततरुचिं प्रकटीकरोति सूक्ष्मेऽपि दुर्गमतरेऽपि गुरुप्रसादम् हाय्यकेन विचरन्नपवर्गमाकेन संसारपङ्कनिचयेन पतत्य मोक्ते कामाक्षि गाढमवलम्ब्य कटाक्षयैष्टिं कामाक्षि सन्तमसौ हरिनीलरात्रं स्तम्भे कटाक्षरुचिपुञ्जमये भवत्या भदोपि भक्तिनिगलैर्मम चित्तःस्ति स्तम्भं च बन्दमपि मुञ्चति हन्तचित्रम् कामाक्षि काश्यमपि सन्ततमज्जनं च विप्रसद्गततरोऽपि भवत्कटाक्षः विप्रसद्गतरलोऽपि भवात्कटाक्षः वै मल्यमन्वहमनञ्जन तां च भो स्थैर्यं च भक्तहृदयाय कथं दधाति मस्मितस्तपकितं मणिकुण्डलां सुः स्तोमा प्रवालरुचिरं शिसिरीकृताशम् कामाक्षि राजति कटाक्षरुचे कदम्बः उद्यानमम्बकरुणा हरिणे क्षणाय कामाक्षि तावककटाक्षमहेन्द्रनीलं सिंहासनं श्रितवतो मकरध्वजस्य साम्राजमङ्गलविधो मणिकुण्डलश्री नीराजनोत्सवतरङ्गीतदीपमाला मातक्षणं स्नपय मां तव वीक्षितेना मन्दाक्षितेन सुजिनैरप प्रवोक्षितेन कामाक्षि कर्मतिनिरोत्कर भास्करेण श्रेयस्करेण तस्करेण प्रेमापगापयसि मज्जन मारचय स्मितां सुकृतभस्म विलेपनश्री कामाक्षिकुण्डलमणिज्युतिवेजालः श्रीकण्ठमेव भजते तव दृष्टिपातः कैवल्यदाय करुणारस किङ्कराय कामाक्षि कन्दलितविभ्रम शङ्कराय आलोकनाय तव भक्तव शङ्कराय मातर्नमोऽस्तु परतन्त्रित शङ्कराय साम्राज्यमङ्गलविधो मकरद्वजस्या माल्यशोभे कामेश्वरी प्रचलदुत्पलवैजयन् चातुर्यमेति तव चञ्चलदृष्टिपातः मार्गेण मङ्गकचकान्तितमोवृतेना मन्दायमानगमना मदनातुरासौ कामाक्षि दृष्टिरयते तव शङ्कराया सङ्केतभूमिमचिराधविसारि गेवा व्रीढानुवृत्तिरमणीकृतसाहचैर्या साहचेर्या लितां गलरुचा ससिशेकरस्य कामाक्षि कान्ति सरसि त्वदपाङ्गलक्ष्मी मन्दं समाश्रयति मज्जनकेलनाय काशायमं सुखमिव प्रकटं धदानो। माणिक्यकुण्डलरुचिं मम ताभिरोधि श्रुत्यन्तसीमनिरतसुतरां च कास्ति कामाक्षि तावककटाक्षन्तिसौ पाशान एव हरिनील हरिणीलमणिषु प्रम्लानतां कुवलयं प्रकटीकरोति नैमित्तिको जलदमे च किमा कतस्ति कामाक्षि शून्यमुपमान् मपाङ्गलक्ष्म्या श्रृङ्गारविभ्रमवति सुतरां सलज्जा नासाग्रमोक्तिकरु च कृतमन्दहासौ कटाक्षसुषमा तव युक्तमेता कामाक्षि चुम्बति दिगम्बरवत्रबिम्बम् <coughs> नीलोत्पलेन मधुपेन च दृष्टिपातः तुल्य इति ते कथमा सैतेन निन्दति यदन्महमिन्दु पादा पादोरुहेण यदसौ कलहायते च ओष्ठप्रभापटलवित्रुममुद्रिते ते, ते। शुभगे। मुककान्ति सिन्धुः कामाक्षिवारि भरपूरणलम्भमानः कालाम्बुवाः सरणिं लभते कटाक्षः मन्दस्मितैर्दवलिता मणिकुण्डलां सु कामाक्षि गदार कामाक्षिमल्लिकुसुमैलवपल्लवैश्च नीलोत्पलैश्च रचितेव विभूतिमाला कामाक्षि शीतलकृपारसनीर्घराम्भं सम्पर्कपक्ष्मलरचुस्त्विद् पाङ्गमाला गोभिः सदा पुररिपोरभिलक्ष्य माणा धूर्वाकदम् म्बकविडम्बन मातनोति हृत्पङ्कजं मम विकासयत् प्रमुष्ठम् नुल्लासमुत्पलरुचेस्तमसां निरोद्ध दोषानुशङ्गजडतां जगतां धुनानः कामाक्षिवीक्षणविलासदिनोदयस्ते चेक्षुर्विमोहयति चन्द्रविभूषणस्य कामाक्षि तावककटाक्षतमप्ररोह प्रत्युग्मकं तु नयनं स्तिमितं मुनि ीणा प्राकाश्यमेव नयतीत परं विचित्रं कामाक्षिवीक्षणरुचा युधिनिर्चितत्पलं निरवशेष गताभिमानम् आगच्छ तत् परिसरं श्रवणावतं सः याजेन नूनमभयार्तन मातनोति आश्चैर्यमम्बमदनाभ्युद यावलम्बः कामाक्षि चञ्चलनिरीक्षण विभ्रमस्ते धैर्यं विधूय तनुते हृदिरागबन्दम् शम्भोस्तमेव विपरीततया मुनीनां जन्तो सकृत्प्रणमतो च तेजस्वितां च निसितां च मतिं सभायां कामाक्षिमाक्षि कझरिमिव का वैकरीं च लक्ष्मीं च पक्ष्मलयति क्षणमी क्षणं ते कादम्बनी किमयतेन जलानुषङ्गं भृङ्गावळी कुरुतेन पद्मं किं वा कलिन्दतनया सहतेन गङ्गा कामाक्षिनिस् चयपदं न तवाक्षीलक्ष्मी काकोलपावकतृणीकरणे पितं कामाक्षि बालकसुधाकरसेकरस्य अत्यन्तशीतलतमोऽप्यनुपस्कारत विमोहयति चित्रमयं कटाक्षम् कार्पण्यपुररसवर्तितमम्बमोहम् कन्दोद्गतं भुवमयं कन्दोद्गतं भवमयं विषपादमपंमे तुङ्गं चिनत्तु तु हि नाद्रिसुते भवत्याः काञ्चीपुरेश्वरि कटाक्षकुठारधार